सुमुखश्च एकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजो विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डः शूर्पकर्णः हेरम्बः स्कन्दपूर्वजः कारणपरचिद्रूपा काञ्चीपुरसीम्निकामपीठगता काचन विहरति करुणा काश्मीरस्तबककोमलाङ्गलता कञ्चन काञ्चीनिलयं करधृतकोदण्डबाणश्रीनिपाशं कठिनस्तनभरनम्रं कैवल्यानन्दकन्दमवलम्बे चिन्तितफलपरिपोषण चिन्तामणिरेव काञ्चीनिलया मे चिरतरसुचरितसुलभा चित्तं शिशिरयतु चित्सुखाधारा कुटिलकचं कठिनकुचं कुन्दस्मितकान्तिकुङ्कुमच्छायं कुरुते विहृतिं काञ्च्यां कुलपर्वतसार्वभौमसर्वस्वं पञ्चशरशास्त्रबोधन परमाचार्येण दृष्टिपातेन काञ्चीसीम्निकुमारी काचन मोहयति कामजेतारं परया काञ्चीपुरया पर्वतपर्यायपीनकुचभरया परतन्त्रा वयमनया पङ्कजसब्रह्मचारिलोचनया ऐश्वर्यमिन्दुमौळेः ऐकात्म्यप्रकृतिकाञ्चिमध्यगतम् ऐन्दवकिशोरशेखरम् ऐदम्पर्यं चकास्ति निगमानां श्रितकम्पासीमानं शिथिलितपरमशिवधैर्यमहिमानं कलये पाटलिमानं कञ्चन कञ्चुकितभुवनभूमानम् आदृतकाञ्चीनिलयाम् आद्याम् आरूढयौवनाटोपाम् आगमवतंसकलिकाम् आनन्दाद्वैतकन्दलीं वन्दे तुङ्गाभिरामकुचभरशृङ्गारितम् आश्रयामि काञ्चीगतं गङ्गाधरपरतन्त्रं शृङ्गाराद्वैततन्त्रसिद्धान्तं काञ्चीरत्नविभूषाम्।